सिद्धिदः। धुण्डिमुण्डो डाकिनीलो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः। तत्त्वानाम् परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत्। दक्षयज्ञप्रथमनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमलो दैत्यवारणवारणः। दंष्ट्रालग्नद्विपघटो देवार्थन्मृगजाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो पदमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्या नित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदः। परात्परः पशुपतिः पूर्णमोदकसारवान्। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः। फलहस्तो फणिपतिः फेत्कारफणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेळीकुतूहली। ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावळिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलवान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षा रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबान्धव विष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्मशमप्राप्तो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारो षडक्षरः। संसारवैद्यः सर्वज्ञो सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनो स्वसंवेद्यः स्वदक्षिणः। ततन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनो हव्यकव्यभुक्। हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपो क्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणीसुरद्रुमः। धर्मप्रद्रोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूपकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषघ्नो पुत्रपौत्रदः। मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः। प्रहरश्च दिवानक्तो अहोरात्रो अहर्निशः। पक्षो मासायनो वर्षायुगः कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करण अंशकः। लग्नो होराकालचक्रो मेरुः सप्तर्षयध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शनीरविः। कालसृष्टिस्थितिर्विश्वस्थावरो जङ्गमो जगत्। भूरापोऽग्निर्मरुद्व्योमाहङ्कृते प्रकृतिः पुमान्। ब्रह्मविष्णुः शिवो रुद्ररीशशक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षो रक्षाश्च किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरिताः शैला भूतो भव्यो भवोद्भवः। साङ्ख्योपातञ्जलो योगः पुराणश्च श्रुतिस्मृतिः। वेदाङ्गाश्च सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः। वैखानसो भागवतो मानुषो पाञ्चरात्रकः। शैवः पाशुपतः कालमुखो भैरवशासनः। शाक्तो वैनायकः सौरो जैनभूर्झकसंहितः। सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः। बन्धो मोक्षः सुखो भोगो योगः सत्य अणुर्महात्। स्वस्ति हुं रूपषड्रूपखड्गभ्रूश्च स्वधामयः। स्वाहारूपः श्रौषड्रूपो वोषड्रूपो वषण्मयः। ज्ञानविज्ञान आनन्दो बोधः संविच्छमो यमः। एको एकाक्षरो एक एकाक्षरपरायणः। एकाग्रधोरेकवीरो एकानेकस्वरूपधृत्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः। त्रैमातुरद्विपदनो द्वन्द्वातीतद्वयातिगः। त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादित्रिशक्तीशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायकरो चतुर्विधफलप्रदः। चतुराननसम्प्रीतश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्थी पूजनप्रीतो चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिछेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डितः। सप्तस्वर्लोकमकुटः सप्तः सप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तछन्दोनिधिः सप्तहोताः सप्तस्वराश्रयः। सप्ताब्धिकेळिकासारः सप्तमातृनिषेवितः। सप्तच्छदामोदमदः सप्तछन्दो मुखप्रियः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणः। अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजाननः। अष्टशक्तिसमृद्धः श्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः। अष्टभैरवसंसेव्य अष्टवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागाननाध्यासी नवनिध्यनुशासिता। नवद्वारघनाधारो नवधारनिकेतनः। नरनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथमहानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गनवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशादिरुद्रैः संस्तुत एकादशाक्षरः। द्वादशोद्दण्डदोद्दण्डद्वादशाङ्कनिकेतनः। त्रयोदशभिदाखिन्न विश्वे देवाधिदैवतः। चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः। चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः। साम पञ्चदशो पञ्चदशी शीतांशु निर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। सप्तसप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। 18 औषधिस्रष्टा 18 मुनिस्मृतः। 18 लिपिव्यष्टिसमष्टिज्ञानकोविदः। 21 पुमान् 21 अङ्गुलिपल्लवः। 24 तत्त्वात्मा 25 पूरुषः। 27 तारेशः 27 योगकृत्। 32 भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। 36 तत्त्वसम्भूतिरष्टत्रिंशत्कशातनुः। नवदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। 50 अक्षरश्रेणिः 50 रुद्रविग्रहः। 50 विष्णुशक्तीशः 50 मातृकालयः। 52 वपुःश्रेणिस्त्रिषष्ट्यक्षरसंश्रयः। 64 निर्णेता 64 कलानिधिः। 64 महासिद्धयोगिनी वृन्दवन्दितः। 68 महातीर्थक्षेत्रभैरवभावनः। 94 मन्त्रात्मा 96 प्रभुः। शतानन्दः शतमखः शतपत्रायते क्षणः। शतानीकः शतधृतः शतधारवरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलावहः। फणमण्डलसाहस्रफणिराजकृतासनः। 10 सहस्रफणाभृत्फणिराजकृतासनः। 88 सहस्रौघमहर्षिस्तोत्रयन्त्रितः। महाकायो महात्मापि चण्डिलश्चेष्टदोरसः। आधारोऽसौ वेदमयो हेरम्बस्कन्दपूर्वजः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। 4 लक्षजपः प्रीतश्चतुर्लक्षप्रकाशितः। 84 लक्ष्याणाम् जीवानाम् देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः। कोटियज्ञप्रमथवः कोटियज्ञफलप्रदः। शिवा भवाद्यष्टकोटिविनायकधुरन्धरः। 7 कोटिमहामन्त्रमन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवता सेव्यरनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः।